देव प्रभो यत्त्वम् पूरूणाम् ईशाम् देवयतीनाम् अग्निम् सूक्तेभिर्वचोभिरीमहेयम् धीमिदन्ययीलके जगादो अग्निम् दधिरेदो वृथम् अविष्मम् तो विधेमते सत्त्वम् नो अद्य सुमना जिहाविता भवावाजेषु सन्ध्या तत्त्वा दूतम् व्रीणीमहे होतारम् विश्ववेदसम् पठस्ते सतो विचरन्त्यत्ययो दिविस्क्रीसन्ति भागवाः देवासस्तावरो नो मित्रो अर्यमासम् दूतम् भ्रत्रविन्धते विश्वांसो अग्ने जयते त्वया धनम् यस्ते ददा समत्याः मन्द्रो होता गृहवासिरग्ने दूतो विशामासि त्वे विश्वासङ्गादायम् व्रता ध्रुवाजानि देवा अगन्वदा त्वे इलग्ने सुभगे यविसमाहूयते हविः तत्पर्णा अद्य सुमना उत परम् यक्षि देवान् सुवीर्या रम्भे मित्थानमस्ति नमुपस्वराजमासते होत्राभिरग्निम् मनोरस्तमिन्धते धर्माम् स्वाधिस्पृधाः घ्नन्तो वृत्रमातरन् रोदसी अपपुरुक्षयाय चक्रिरे भुवर्कन्वे वृषाद्युम्याहो नः क्रन्दतस्वोकविष्टिषु संसीदस्व महाकाशिशोचस्वदेव वीतमः विधो ममग्ने अरुणम् मीयेद्यसृजप्रशस्तदर्शनम् यन्त्वा देवा सोमनवेदधुलिहयजिष्टम् नव्यवाहन यङ्कन्भो मेध्यादिजर्धनस्पदम् यम् मृगायमोपस्तुतः अग्निम् मेध्यादिजिष्कन्वादीधरितादधि तस्य प्रेणोदीदियुस्तमिमानिजस्तमग्निम् वर्धयामसि राजस्फूर्धिस्वधावोऽस्ति देग्ने देवेष्वाप्यम् संवादस्य श्रुत्यस्य राजसितनो मृणमहासि ऊर्ध्वभूषणभूतये तिष्ठा देवो न सविता ऊर्ध्वो वाजस्य सनीताय दञ्जभिर्वागद्भिर्विक्मयामहे ऊर्ध्वो नः पाच्यम् न सोनिकेतुना विश्वन्दमतृणन्दः ऋधीनभूर्ध्वान् शरथाय जीवसे विदा देवेषु नोदुवाः पाहिनो अग्ने रक्षसः पाहि धूर्तेरराम्नः पाहिरीषदुतपादिघांसतो बृहद्भातो जविष्य घने भविष्मद्विजश्चराम् हस्तपद्यम् भयो अस्मद्धृगन् यो मर्त्यश्चिशीते अत्यक्तभिर्मानः सरिपुरीशत अग्निर्वौने सुवीर्यमग्निः कन्वाय सौभगम् अग्निः प्रावन् मित्रोदमेध्यादिमग्निः सातावोपस्तुतम् अग्निना दुर्वसंयतुम् परामत उग्रादेवम् भवामहे अग्निर्न यन्नववास्त्वम् बृहद्रथम् दुर्पीतिम् दस्य भेदः नित्वामग्ने मनुर्दधे ज्योतिर्जनायुधस्वते ईते सकन्वाऋतजातवक्षितो यन्नमस्यन्ति दृष्टयाः तेषासो अग्ने नमावन्तो अर्चयो भीमासो नः प्रतीतये रक्षस्विनः सदविद्यातुमावतो विश्वम् समत्रिणम्